वीणामुपलालयन्ती मन्दलसां मञ्जुलवाग्विलासा महेन्द्रनीलद्युतिकोमलाङ्गीं मातङ्गकन्यां मनसा स्मरामि। चतुर्भुजे चन्द्रकलावतंसे कुचोन्नते कुङ्कुमरागशोने पुण्ड्रेक्षु पाशाङ्कुशपुष्पबाणहस्ते नमस्ते जगदैकमातः। माता मरकत श्याम मातङ्गि मदशालिनी कुर्यात् कदक्षं कल्याणि कदम्बवनवासिनी। जय मातङ्गतनये जय नीलोत्पलद्युते जय सङ्गीतरसिके जय लीलसुखप्रिये। जय जननी सुधा समुद्रान्तरुद्ययन्मणिद्वीप सम्रूढविल्वडविमध्य कल्पद्रुमकल्पकाडम्बवासप्रिये क्रीतिवासप्रिये सर्वलोकप्रिये सदाररब्धसङ्गीतसम्भावना सम्भ्रमलोलनि पस्रगबाधचूलिसनाधृतिके सानुमत्पुत्रिके शेखरीभूतशीतं सुरेखा मयूखवलिबद्धसुस्निग्धनीलालकश्रेणिशृङ्गारिते लोकसम्भाविते कामलीलाधनुस्सनिभबृल्दतपुष्पसन्दोह सन्देहकृल्लोचने वाक्सुदासे चाने चारुगोर्चना पङ्गकेलीललाभिरामि सुरामे रमे प्रुल्लसद्वल्लिका मौक्तिका श्रेणिका चन्द्रिका मण्डोलद्भसिलावण्यगण्डस्थलन्यता कस्तूरिका पात्ररेखा समुद्भूतसौरभ्या सम्भ्रान्तभृङ्गङ्गनगीतसन्त्री भवन्मन्त्र तन्त्री स्वरे सुस्वरे भस्वरे वल्लकी वदन प्रक्रिय लोलतालिदलब्ध तडङ्गभूष विश्वन्विते सिद्धसम्मन्विते दिव्यहलमदोद्वेलहेललसचक्षुरन्दोलन श्रीसंक्षिप्तकारणैकनीलोत्फले पूरितशेषलोकपि वाञ्छफले श्रीफले स्वेदबिन्दूलसत्फललावण्यनित्यानन्द सन्दोह सन्देहकृन्नसिकमौक्तिके सर्वविश्वात्मिके कालिके मुक्तमन्दस्मितोधर व्यक्तस्फुरल्पूग तम्बूलकर्पूरकन्दोल्करे ज्ञानमुदाकरे सर्वसम्पत्करे पद्मभस्वत्करे श्रीकरे कुण्डपुष्पद्युति स्निग्धदन्तवल्लि निर्मललोलकल्लोल सम्मेलन स्मरसोनधरे चारु वीणाधरे पक्वबिम्बाधरे सुललित नव्वयवारम्भ चन्द्रयोद्वले लावण्य दुर्गदैरन्वैर् भवत्कम्बुबेभोगभृत्कन्धरे सत्कलामन्दिरे मन्दरे दिव्यरत्नप्रभबन्धुहृच्चान्न हारादिभूष संयुध्योते मनद्वद्यङ्गशोभे शुभे रत्नकेयूररश्मिचडपल्लवप्रुल्लसत् द्रुल्लताराजिते योगिभिः पूजिते विश्वदिग्मण्डलव्यापि माणिक्यतेज पुरत्कङ्कणलङ्कृते विप्रमङ्गलङ्कृते सदुभिः पूजिते वसररम्भवेलसंजृम्भमनरविन्द प्रतिद्वन्द्वे पाणिद्वये सन्तोऽध्ययाध्यये अद्वये दिव्यरत्नोर्मि। दिथिकादिथीति स्तोम सन्ध्यायमनगुळि पालवद्यन्नकेन्दु प्रभामण्डले सन्नदगण्डले चित्प्रभमण्डले प्रोल्लसत्कुण्डले तारकजलनीकसहारवल्लिस्मेरचरुस्थन भोगभरणमन्मद्यवल्ली वल्लिचेरवेचि संयुध्यन्द स्मुल्लसा सन्दर्शितकरसौन्दर्यरत्नाकरे वल्ले विभृत्करे किं करशेखरे हेमकुम्भोपमुतुङ्गवक्षोज परवनम्रे त्रिलोकवनम्रे लसद्वृतगम्भीरनाभिसरस्थिर शैवलसङ्गाकर श्यामरोमावली भूषणे मञ्जुसम्भाषणे चारुसिञ्चत्कटिस्तूरनीबरिस्तङ्ग लीलाधनुसिञ्चनीलाम्बरे दिव्यरत्नाम्बरे पद्मरगोलसम्मेखलमौक्तिश्रेणी शोभिजतस्वर्णभूभृतले चन्द्रिकाशीतले विकासिते नवकिं सुखतारदिव्यं सुखचन्न चारूरशोभपरभूत सिन्धूरसोनया मनीन्द्रमातङ्गहस्तर्गले वैभवन्नर्गले श्यामले कोमलस्निग्धा नीलोत्पलपदित आनङ्गतुन्नेरसङ्गाकरे धरजङ्गलते चारुलीलागते नम्रदिक्पल श्रीमन्तिनि कुन्तलस्निग्ध नीलप्रभापुञ्जसञ्जातदुर्वङ्गुरसङ्गी सारङ्गसंयोगरिङ्गन्नकेन्दुज्ज्वले प्रोज्ज्वले निर्मले ब्रह्मदेवेश लक्ष्मीश भूतेश तोयेश वनीश कीनेश दैत्येश यक्षेश वव्यग्निकोटीरमाणिक्यसङ्घुष्टबालतपोदम लक्षरशारुण्यतारुण्य लक्ष्मीगृहीताङ्घ्रि पद्मे सुपद्मे उमे सुरुचिरनवरत्नपीठस्थिते सुष्ठिते रत्नपद्मासने रत्नसिंहासने शङ्खपद्मद्वायोपरिस्थिते विश्रुते तत्र विघ्नेश दुर्गवतु क्षेत्रफलैर्युते मातमातङ्गकन्यासमूहन्विते भैरवैरष्टाभिवेष्टिते मञ्जुलमेनकद्यङ्गनामानिते देवि वामादिभिशक्तिः सेविते मातृकामण्डलैर्मण्डिते यक्षगन्धर्वसिद्धङ्गणमण्डलैरर्चिते पञ्चबाणात्मिके पञ्चबाणेन रत्य च सम्भाविते प्रीतिभजा वसन्तेन चानन्दिते भक्तिभाजं परं श्रेयसे कल्पसे योगिनां मानसे द्योतसे गीतविद्या विनोदति तृष्णेन कृष्णेन सम्पूज्यसे भक्तिमश्चेदश वेदश स्तूयसे विश्वहृदयनवद्येन विद्यादैर्घीयसे श्रवणहरण दक्षिणक्वनय वीणय किन्नरैर्गीयसे यक्षगन्धर्वसिद्धङ्गणमण्डलैरार्च्यसे सर्वसौभाग्यवाञ्चवहिर्वधुधिर्सुराणां समाराध्यसे सर्वविद्याविशेषात्मकं च दुगतसमुच्चारणं कण्डमुलोलसद्वर्णरजितरयं कोमलश्यामलोधरपक्षद्वयं तुण्डशोभति दूरीभवत्किशुकं तरं सुखं ललयत्नि परिक्रीडसे पाणिपद्मद्वयेन क्षमलापि। किं ज्ञानसरत्मात्मकं पुष्टङ्कगुशं पाशबिभ्रति येन सञ्चित्यसे तस्य वक्तरन्तरल्गद्य पद्यात्मिके भारतीर्निस्सरत् येन वा एव का भक्तिकृतिर्भव्यसे तस्य वस्य भवन्ति स्त्रिये पुरुष येन वा सतकुम्भद्युतिर्भावस्ये सोऽपि लक्ष्मीसहस्रैर्परिक्रीडते। किं न सिद्ध्येद्वपुश्यामलं कोमलं चन्द्रचूडान्वितं तव कन्द्यते तस्य केळीवनं नन्दनं तस्य भद्रसनं भूतलं तस्य गीर्देवत किं करि तस्य चग्नकरे श्रीस्वायम्। सर्वतीर्थात्मिके सर्वमन्त्रात्मिके सर्वयन्त्रात्मिके सर्वशक्त्यात्मिके सर्वपीडात्मिके सर्वतत्त्वात्मिके सर्वविद्यात्मिके सर्वयोगात्मिके सर्वनादात्मिके सर्वशब्दात्मिके सर्वविश्वात्मिके सर्ववर्गात्मिके सर्वसर्वात्मिके सर्वगे सर्वरूपे जगन्मातृके पाहि मां पाहि मां पाहि मां। देवि तुभ्यां नमो देवि तुभ्यां नमो देवि तुभ्यां नमो नमः। इति श्यामलादण्डकं सम्पूर्णम्। माणिक्यवीणामुपलालयन्तीं मन्दलसां मञ्जुलवाग्विलासां महेन्द्रनीलद्युतिकोमलाङ्गीं मातङ्गकन्यां मनसा स्मरामि। चतुर्भुजे चन्द्रकलावतंसे कुचोन्नते कुङ्कुमरागशोने पुण्ड्रेक्षु पाशाङ्कुशपुष्पबाणहस्ते नमस्ते जगदैकमातः। माता मरकतश्याममातङ्गि मदशालिनी कुर्यात् कदक्षं कल्याणि कदम्बवनवासिनी। जय मातङ्गतनये जय नीलोत्पलद्युते जय सङ्गीतरसिके जय लीलसुखप्रिये। जय जननी सुधा समुद्रान्तरुद्ययन्मणिद्वीप सम्रूढविल्वडविमध्य कल्पद्रुमकल्पकाडम्बवासप्रिये क्रीतिवासप्रिये सर्वलोकप्रिये सदाररब्धसङ्गीतसम्भावना सम्भ्रमलोलने पस्रगबाधचूलिसनाधृतिके सानुमत्पुत्रिके शेखरीभूतशीतं सुरेखा मयूखवलिबद्धसुस्निग्धनीलालकश्रेणिशृङ्गारिते लोकसम्भाविते कामलीलाधनुस्सनिभबृल्दतपुष्पसन्दोह सन्देहकृल्लोचने वाक्सुदासे चाने चारुगोर्चना पङ्गकेलीललाभिरामि सुरामे रमे प्रुल्लसद्वल्लिका मौक्तिका श्रेणिका चन्द्रिका मण्डोलद्भसिलावण्यगण्डस्थलन्यता कस्तूरिका पात्ररेखा समुद्भूतसौरभ्या सम्भ्रान्तभृङ्गङ्गनगीतसन्त्री भवन्मन्त्र तन्त्री स्वरे सुस्वरे भस्वरे। वल्लकी वदन प्रक्रिय लोल तालिदलब्ध तडङ्गभूष विश्वन्विते सिद्ध सम्मन्विते। दिव्यहलमदोद्वेलहेलल सचक्षुरन्दोलन श्रीसंक्षिप्तकारणैकनीलोत्फले पूरितशेषलोकपि वाञ्छफले श्रीफले। स्वेदबिन्दूळ सत्फललावण्य नित्यानन्द सन्दोह सन्देह कृन्नसिकमौक्तिके सर्वविश्वात्मिके कालिके। मुक्तमन्दस्मितोधर व्यक्तस्फुरल्पूग तम्बूल कर्पूर कन्दोल्करे ज्ञानमुदाकरे सर्वसम्पत्करे पद्मभस्वत्करे श्रीकरे। कुण्डपुष्पद्युति स्निग्धदन्तवल्लि निर्मललोलकल्लोल सम्मेलन स्मरसोनधरे चारु वीणाधरे पक्वबिम्बाधरे। सुललित नव्ययवारम्भ चन्द्रयोद्वले लावण्य दुर्गदैरन्वैर भवत्कम्बुबेभोगभृत्कन्धरे सत्कलामन्दिरे मन्दरे। दिव्यरत्नप्रभबन्धुहृच्चान हारादिभूष संयुध्योते मनद्वद्यङ्गशोभे शुभे। रत्नकेयूररश्मिचडपल्लव प्रोल्लसत् द्रुल्लताराजिते योगिभिः पूजिते। विश्वदिग्मण्डलव्यापि माणिक्य तेज पुरत्कङ्कणलङ्कृते विभ्रमङ्लङ्कृते सदुभिः पूजिते। वसररम्भवेळ संजृम्भमनरविन्द प्रतिद्वन्द्वे पाणिद्वये सन्तोऽध्ययाध्यये अद्वये। दिव्यरत्नोर्मिकादितीति स्तोम सन्ध्यायमनगुळि पालवद्यन्नकेन्दु प्रभामण्डले सन्नदगण्डले चित्प्रभमण्डले प्रोल्लसत्कुण्डले। तारकजलनीकसहारवल्लि स्मेरचरुस्थन भोगभरणमन्मध्यवल्ली वल्लिचेरवेचि संयुध्यन्द स्मुल्लसा सन्दर्शितकरसौन्दर्यरत्नाकरे वल्ले विभृत्करे किं करश्रीकरे। हेमकुम्भोपमुतुङ्गवक्षोज पर्वनम्रे त्रिलोकवनम्रे लसद्वृतगम्भीरनाभिसरस्थिर सैवलसङ्गाकर श्यामरोमावली भूषणे मञ्जुसम्भाषणे। चारुसिञ्चत्कटिस्तूरनीबरिस्तङ्ग लीलाधनुसिञ्चनीलाम्बरे दिव्यरत्नाम्बरे। पद्मरगोलसम्मेखलमौक्तिश्रेणि शोभिजतस्वर्णभूभृतले चन्द्रिकाश्रीतले। विकासिते नवकिं सुखतारदिव्यं सुखचन्न चारोरशोभपरभूत सिन्धूरसोनया मनीन्द्रमातङ्गहस्तर्गले वैभवन्नर्गले श्यामले। कोमलस्निग्धा नीलोत्पलपदित आनङ्गतुन्नेरसङ्गाकरे धरजङ्गलते चारुलीलागते। नम्रदिक्फल श्रीमन्तिनि कुन्तलस्निग्ध नीलप्रभापुञ्जसञ्जातदुर्वङ्गुरसङ्गी सारङ्गसंयोगरिङ्गन्नकेन्दुज्ज्वले प्रोज्ज्वले निर्मले। ब्रह्मदेवेश लक्ष्मीश भूतेश तोयेश वनीश कीनेश दैत्येश यक्षेश वव्यग्निकोटीरमाणिक्यसङ्घुष्टबालतपोदम। लक्षरशारुण्यतारुण्य लक्ष्मीगृहीताङ्घ्रिपद्मे सुपद्मे उमे। सुरुचिरनवरत्नपीठस्थिते सुष्ठिते रत्नपद्मासने रत्नसिंहासने शङ्खपद्मद्वायोपरिस्थिते विश्रुते। तत्र विघ्नेश दुर्गवतु क्षेत्रफलैर्युते मातमातङ्गकन्यासमूहन्विते भैरवैरष्टाभिर्वेष्टिते। मञ्जुलमेनकद्यङ्गनामानिते देवि वामादिभिशक्तिः सेविते मातृकामण्डलैर्मण्डिते यक्षगन्धर्वसिद्धङ्गणमण्डलैरर्चिते पञ्चबाणात्मिके पञ्चबाणेन रत्य च सम्भाविते प्रीतिभजा वसन्तेन चानन्दिते। भक्तिभाजं परं श्रेयसे कल्पसे योगिनां मानसे द्योतसे गीतविद्या विनोदति तृष्णेन कृष्णेन सम्पूज्यसे। भक्तिमश्चेदश वेदश स्तूयसे विश्वहृदयनवद्येन विद्यादैर्गीयसे। श्रवणहरण दक्षिणक्वनय वीणय किन्नरैर्गीयसे यक्षगन्धर्वसिद्धङ्गणमण्डलैरार्च्यसे। सर्वसौभाग्यवाञ्चवहिर्वधुधिर्सुराणां समाराध्यसे। सर्वविद्याविशेषात्मकं च दुगतसमुच्चारणं कण्डमुलोलसद्वर्णरजितरयं कोमलश्यामलोधरपक्षद्वयं तुण्डशोभति दूरीभवत्किशुकं तरं सुखं ललयत्नि परिक्रीडसे। पाणिपद्मद्वये नक्षमलापि पटिकीं ज्ञानसरत्मात्मकं पुष्टङ्कगुषं पाशबिभ्रति येन सञ्चित्यसे तस्य वक्तरन्तरल्गद्य पद्यात्मिके भारती निस्सरत् येन वा एव का भक्तिकृतिर्भव्यसे तस्य वस्य भवन्ति स्त्रिये पुरुष येन वा। सतकुम्भद्युतिर्भावस्ये सोऽपि लक्ष्मी सहस्रैर्परिक्रीडते। किं न सिद्ध्येद्वपुश्यामलं कोमलं चन्द्रचूडान्वितं तव कन्द्यते तस्य केळीवनं नन्दनं तस्य भद्रसनं भूतलं तस्य गीर्देवत किं करि तस्य चग्नकरे श्रीस्वायम्। सर्वतीर्थात्मिके सर्वमन्त्रात्मिके सर्वयन्त्रात्मिके सर्वशक्त्यात्मिके सर्वपीडात्मिके सर्वतत्त्वात्मिके सर्वविद्यात्मिके सर्वयोगात्मिके सर्वनादात्मिके सर्वशब्दात्मिके सर्वविश्वात्मिके सर्ववर्गात्मिके सर्वसर्वात्मिके सर्वगे सर्वरूपे जगन्मातृके पाहि मां पाहि मां पाहि मां। देवि तुभ्यां नमो देवि तुभ्यां नमो देवि तुभ्यां नमो नमः। इति श्यामलादण्डकं सम्पूर्णम्। माणिक्यवीणामुपलालयन्तीं मण्डलसौन्दर्यमण्डिताङ्गीं। मनसा मञ्जुलवाग्विलासा महेन्द्रनीलद्युतिकोमलाङ्गीं मातङ्गकन्यां मनसा स्मरामि। चतुर्भुजे चन्द्रकलावतंसे कुचोन्नते कुङ्कुमरागशोने पुण्ड्रेक्षु पाशाङ्कुशपुष्पबाणहस्ते नमस्ते जगदैकमातः। माता मरकत श्याम मातङ्गि मदशालिनी कुर्यात् कदक्षं कल्याणि कदम्बवनवासिनी। जय मातङ्गतनये जय नीलोत्पलद्युते जय सङ्गीतरसिके जय लीलसुखप्रिये। जय जननी सुधा समुद्रान्तरुद्ययन्मणिद्वीप संरूढविल्वडविमध्य कल्पद्रुमकल्पकाडम्बवासप्रिये क्रीतिवासप्रिये सर्वलोकप्रिये सदाररब्धसङ्गीतसम्भावना सम्भ्रमलोलने पस्रगबाधचूलिसनाधृतिके सानुमत्पुत्रिके शेखरीभूतशीतं सुरेखा मयूखवलिबद्धसुस्निग्धनीलालकश्रेणिशृङ्गारिते लोकसम्भाविते कामलीलाधनुस्सनिभबृल्दतपुष्पसन्दोह सन्देहकृल्लोचने वाक्सुदासे चाने चारुगोर्चना पङ्गकेलीललाभिरामि सुरामे रमे प्रुल्लसद्वल्लिका मौक्तिका श्रेणिका चन्द्रिका मण्डोलद्भसिलावण्यगण्डस्थलन्यता कस्तूरिका पात्ररेखा समुद्भूतसौरभ्या सम्भ्रान्तभृङ्गङ्गनगीतसन्त्री भवन्मन्त्र तन्त्री स्वरे सुस्वरे भस्वरे वल्लकी वदन प्रक्रिय लोलतालिदलब्ध तडङ्गभूष विश्वन्विते सिद्धसम्मन्विते दिव्यहलमदोद्वेलहेललसचक्षुरन्दोलन श्रीसंक्षिप्तकारणैकनीलोत्पले पूरितशेषलोकपि वाञ्छफले श्रीफले स्वेदबिन्दूलसत्फललावण्यनित्यानन्द सन्दोहसन्देहकृन्नसिकमौक्तिके सर्वविश्वात्मिके कालिके मुक्तमन्दस्मितोधरव्यक्तस्फुरल्पूग तम्बूलकर्पूरकन्दोल्करे ज्ञानमुदाकरे सर्वसम्पत्करे पद्मभस्वत्करे श्रीकरे कुण्डपुष्पद्युति स्निग्धदन्तवल्लि निर्मललोलकल्लोल सम्मेलन स्मरसोनधरे चारु वीणाधरे पक्वबिम्बाधरे सुललित नव्वयव्वारम्भ चन्द्रयोद्वले लावण्य दुर्गदैरन्वैर भवत्कम्बुबेभोगभृत्कन्धरे सत्कलामन्दिरे मन्दरे दिव्यरत्नप्रभबन्धुहृच्चान्न हारादिभूष संयुध्योते मनद्वद्यङ्गशोभे शुभे रत्नकेयूररश्मिचडपल्लवप्रुल्लसत् द्रुल्लताराजिते योगिभिः पूजिते विश्वदिग्मण्डलव्यापि माणिक्यतेज पुरत्कङ्कणलङ्कृते विभ्रमङ्लङ्कृते सदुभिः पूजिते वसररम्भवेलसंजृम्भमनरविन्द प्रतिद्वन्द्वे पाणिद्वये सन्तोऽध्ययाध्यये अद्वये दिव्यरत्नोर्मिकादितीति स्तोम सन्ध्यायमनगुळि पालवद्यन्नकेन्दु प्रभामण्डले सन्नदगण्डले चित्प्रभमण्डले प्रोल्लसत्कुण्डले तारकजलनीकसहारवल्लि स्मेरचरुस्थन भोगभरणमन्मद्यवल्ली वल्लिचेरवेचि संयुध्यन्द स्मुल्लसा सन्दर्शितकरसौन्दर्यरत्नाकरे वल्ले विभृत्करे किं करशेखरे हेमकुम्भोपमुतुङ्गवक्षोजपरवनम्रे त्रिलोकवनम्रे लसद्वृतगम्भीरनाभिसरस्थिर शैवलसङ्गाकर श्यामरोमावली भूषणे मञ्जुसम्भाषणे चारुसिञ्चत्कटिस्तूरनीबरिस्तङ्ग लीलाधनुसिञ्चनीलाम्बरे दिव्यरत्नाम्बरे पद्मरगोलसम्मेखलमौक्तिश्रेणि शोभिजतस्वर्णभूभृतले चन्द्रिकाशीतले विकासिते नवकिं सुखतारदिव्यं सुखचन्न चारूरशोभपरभूत सिन्धूरसोनया मणीन्द्रमातङ्गहस्तर्गले वैभवन्नर्गले श्यामले कोमलस्निग्धा नीलोत्पलपदित आनङ्गतुन्नेरसङ्गाकरे धरजङ्गलते चारुलीलागते नम्रदिक्पल श्रीमन्तिनि कुन्तलस्निग्ध नीलप्रभापुञ्जसञ्जातदुर्वङ्गुरसङ्गी सारङ्गसंयोगरिङ्गन्नकेन्दुज्ज्वले प्रोज्ज्वले निर्मले ब्रह्मदेवेश लक्ष्मीश भूतेश तोयेश वनीश कीनेश दैत्येश यक्षेश वव्यग्निकोटीरमाणिक्यसङ्घुष्टबालतपोदम लक्षरशारुण्यतारुण्य लक्ष्मीगृहीताङ्घ्रि पद्मे सुपद्मे उमे सुरुचिरनवरत्नपीठस्थिते सुष्ठिते रत्नपद्मासने रत्नसिंहासने शङ्खपद्मद्वायोपरिस्थिते विश्रुते तत्र विघ्नेश दुर्गवतु क्षेत्रफलैर्युते मातमातङ्गकन्यासमूहन्विते भैरवैरष्टाभिवेष्टिते मञ्जुलमेनकद्यङ्गनामानिते देवि वामादिभिशक्तिः सेविते मातृकामण्डलैर्मण्डिते यक्षगन्धर्वसिद्धङ्गणमण्डलैरर्चिते पञ्चबाणात्मिके पञ्चबाणेन रत्य च सम्भाविते प्रीतिभज वसन्तेन चानन्दिते भक्तिभाजं परं श्रेयसे कल्पसे योगिनां मानसे द्योतसे गीतविद्या विनोदति तृष्णेन कृष्णेन सम्पूज्यसे भक्तिमश्चेदश वेदश स्तूयसे विश्वहृदयनवद्येन विद्यादैर्गीयसे श्रवणहरण दक्षिणक्वनय वीणय किन्नरैर्गीयसे यक्षगन्धर्वसिद्धङ्गणमण्डलैरार्च्यसे सर्वसौभाग्यवाञ्चवहिर्वधुधिर्सुराणां समाराध्यसे सर्वविद्याविशेषात्मकं च दुगतसमुच्चारणं कण्डमुलोलसद्वर्णरजितरयं कोमलश्यामलोधरपक्षद्वयं तुण्डशोभति दूरीभवत्किशुकं तरं सुखं ललयत्नि परिक्रीडसे पाणिपद्मद्वयेन क्षमलापि। स्फटिकीं ज्ञानसरत्मात्मकं पुष्टङ्कगुशं पाशबिभ्रति येन सञ्चित्यसे तस्य वक्तरन्तरल्गद्य पद्यात्मिके भारती निःसरत्। येन वा एव का भक्तिकृतिर्भव्यसे तस्य वस्य भवन्ति स्त्रिये पुरुष येन वा। सतकुम्भद्युतिर्भावस्ये सोऽपि लक्ष्मीसहस्रैर्परिक्रीडते। किं न सिद्ध्येद्वपुश्यामलं कोमलं चन्द्रचूडान्वितं तव कन्द्यते। तस्य केळीवनं नन्दनं तस्य भद्रसनं भूतलं तस्य गीर्देवत किं करि तस्य चग्नकरे श्रीस्वायम्। सर्वतीर्थात्मिके सर्वमन्त्रात्मिके सर्वयन्त्रात्मिके सर्वशक्त्यात्मिके सर्वपीडात्मिके सर्वतत्त्वात्मिके सर्वविद्यात्मिके सर्वयोगात्मिके सर्वनादात्मिके सर्वशब्दात्मिके सर्वविश्वात्मिके सर्ववर्गात्मिके सर्वसर्वात्मिके सर्वगे सर्वरूपे जगन्मातृके पाहि मां पाहि मां पाहि मां। देवि तुभ्यां नमो देवि तुभ्यां नमो देवि तुभ्यां नमो नमः। इति श्यामलादण्डकं सम्पूर्णम्। माणिक्यवीणामुपलालयन्तीं मन्दलसां मञ्जुलवाग्विलासां महेन्द्रनीलद्युतिकोमलाङ्गीं मातङ्गकन्यां मनसा स्मरामि। चतुर्भुजे चन्द्रकलावतंसे कुचोन्नते कुङ्कुमरागशोने पुण्ड्रेक्षु पाशाङ्कुशपुष्पबाणहस्ते नमस्ते जगदैकमातः। माता मरकतश्याममातङ्गि मदशालिनी कुर्यात् कदक्षं कल्याणि कदम्बवनवासिनी। जय मातङ्गतनये जय नीलोत्पलद्युते जय सङ्गीतरसिके जय लीलसुखप्रिये। जय जननी सुधा समुद्रान्तरुद्ययन्मणिद्वीप संरूढविल्वडविमध्य कल्पद्रुमकल्पकाडम्बवासप्रिये क्रीतिवासप्रिये सर्वलोकप्रिये सदाररब्धसङ्गीतसम्भावना सम्भ्रमलोलनि पस्रगबाधचूलिसनाधृतिके सानुमत्पुत्रिके शेखरीभूतशीतं सुरेखा मयूखवलिबद्धसुस्निग्धनीलालकश्रेणिशृङ्गारिते लोकसम्भाविते कामलीलाधनुस्सनिभबृल्गतपुष्पसन्दोह सन्देहकृल्लोचने वाक्सुदासे चाने चारुगोर्चना पङ्गकेलीललाभिरामि सुरामे रमे प्रुल्लसद्वल्लिका मौक्तिका श्रेणिका चन्द्रिका मण्डोलद्भसिलावण्यगण्डस्थलन्यता कस्तूरिका पात्ररेखा समुद्भूतसौरभ्या सम्भ्रान्तभृङ्गङ्गनगीतसन्त्री भवन्मन्त्र। तन्त्री स्वरे सुस्वरे भस्वरे। वल्लकी वदन प्रक्रिय लोलतालिदलब्ध तडङ्गभूष विश्वन्विते सिद्धसम्मन्विते। दिव्यहलमदोद्वेलहेलल सचक्षुरन्दोलन श्रीसंक्षिप्तकारणैकनीलोत्फले पूरितशेषलोकपि वाञ्छफले श्रीफले। स्वेदबिन्दूलसत्फललावण्यनित्यानन्द सन्दोह सन्देह कृन्नसिकमौक्तिके सर्वविश्वात्मिके कालिके। मुक्तमन्दस्मितोधर व्यक्तस्फुरल्पूग तम्बूलकर्पूरकन्दोल्करे ज्ञानमुदाकरे सर्वसम्पत्करे पद्मभस्वत्करे श्रीकरे। कुण्डपुष्पद्युति स्निग्धदन्तवल्लि निर्मललोलकल्लोल सम्मेलन स्मरसोनधरे चारु वीणाधरे पक्वबिम्बाधरे। सुललित नव्ययवारम्भ चन्द्रयोद्वले लावण्य दुर्गदैरन्वैर् भवत्कम्बुबेभोगभृत्कन्धरे सत्कलामन्दिरे मन्दरे। दिव्यरत्नप्रभबन्धुहृच्चान्न हारादिभूष संयुध्योते मनद्वद्यङ्गशोभे शुभे। रत्नकेयूररश्मिचडपल्लवप्रुल्लसत् दृल्लताराजिते योगिभिः पूजिते। विश्वदिग्मण्डलव्यापि माणिक्यतेज पुरत्कङ्कणलङ्कृते विभ्रमङ्लङ्कृते सदुभिः पूजिते। वसररम्भवेलसंजृम्भमनरविन्द प्रतिद्वन्द्वे पाणिद्वये सन्तोऽध्ययाध्यये अद्वये। दिव्यरत्नोर्मिकादितीति स्तोम सन्ध्यायमनगुलिपालवद्यन्नकेन्दु प्रभामण्डले सन्नदगण्डले चित्प्रभमण्डले प्रुल्लसत्कुण्डले। तारकजलनीकसहारवल्लिस्मेरचरुस्थन भोगभरणमन्मध्यवल्ली वल्लिचेरवेचि संयुध्यन्त स्मुल्लसा सन्दर्शितकरसौन्दर्यरत्नाकरे वल्ले विभृत्करे किं करशेखरे। हेमकुम्भोपमुतुङ्गवक्षोजपरवनम्रे त्रिलोकवनम्रे लसद्वृतगम्भीरनाभिसरस्थिर शैवलसङ्गाकर श्यामरोमावली भूषणे मञ्जुसम्भाषणे। चारुसिञ्चत्कटिस्तूरनीबरिस्तङ्ग लीलाधनुसिञ्चनीलाम्बरे दिव्यरत्नाम्बरे। पद्मरगोलसम्मेखलमौक्तिश्रेणी शोभिजतस्वर्णभूभृतले चन्द्रिकाश्रीतले। विकासिते नवकिं सुखतारदिव्यं सुखचन्न चारूरशोभपरभूत सिन्धूरसोनया मणीन्द्रमातङ्गहस्तर्गले वैभवन्नर्गले श्यामले। कोमलस्निग्धा नीलोत्पलपदित आनङ्गतुन्नेरसङ्गाकरे धरजङ्गलते चारुलीलागते। नम्रदिक्पल श्रीमन्तिनि कुन्तलस्निग्ध नीलप्रभापुञ्जसञ्जातदुर्वङ्गुरसङ्गी सारङ्गसंयोगरिङ्गन्नकेन्दुज्ज्वले प्रोज्ज्वले निर्मले। प्रह्वदेवेश लक्ष्मीश भूतेश तोयेश वनीश कीनेश दैत्येश यक्षेश। भव्यग्निकोटीरमाणिक्यसङ्घुष्टबालतपोदम लक्षरशारुण्यतारुण्य लक्ष्मीगृहीताङ्घ्रि पद्मे सुपद्मे उमे। सुरुचिरनवरत्नपीठस्थिते सुष्ठिते रत्नपद्मासने रत्नसिंहासने शङ्खपद्मद्वायोपरिस्थिते विश्रुते। तत्र विघ्नेश दुर्गवतु क्षेत्रफलैर्युते मातमातङ्गकन्यासमूहन्विते भैरवीरष्टाभिर्वेष्टिते। मञ्जुलमेनकद्यङ्गनामानिते देवि वामादिभिशक्तिः सेविते मातृकामण्डलैर्मण्डिते यक्षगन्धर्वसिद्धङ्गणमण्डलैरर्चिते पञ्चबाणात्मिके पञ्चबाणेन रत्य च सम्भाविते प्रीतिभजा वसन्तेन चानन्दिते। भक्तिभाजं परं श्रेयसे कल्पसे योगिनां मानसे द्योतसे गीतविद्या विनोदति तृष्णेन कृष्णेन सम्पूज्यसे। भक्तिमश्चेदश वेदश स्तूयसे विश्वहृदयनवद्येन विद्यादैर्गीयसे। श्रवणहरण दक्षिणक्वनय वीणय किन्नरैर्गीयसे यक्षगन्धर्वसिद्धङ्गणमण्डलैरार्च्यसे। सर्वसौभाग्यवाञ्चवहिर्वधुधिर्सुराणां समाराध्यसे। सर्वविद्याविशेषात्मकं च दुगतसमुच्चारणं कण्डमुलोलसद्वर्णरजितरयं कोमलश्यामलोधरपक्षद्वयं तुण्डशोभति दूरीभवत्किशुकं तरं सुखं ललयत्नि परिक्रीडसे। पाणिपद्मद्वये नक्षमलापि पटिकीं ज्ञानसरत्मात्मकं पुष्टङ्कगुषं पाशबिभ्रति येन सञ्चित्यसे तस्य वक्तरन्तरल्गद्य पद्यात्मिके भारती निस्सरत् येन वायेव का भक्तिकृतिर्भव्यसे तस्य वस्य भवन्ति स्त्रिये पुरुष येन वा। सतकुम्भद्युतिर्भावस्ये सोऽपि लक्ष्मी सहस्रैर्परिक्रीडते। किन्न सिद्ध्येद्वपुश्यामलं कोमलं चन्द्रचूडान्वितं तव कन्द्यते तस्य केळीवनं नन्दनं तस्य भद्रसनं भूतलं तस्य गीर्देवत किं करि तस्य चग्नकरे श्रीस्वायम्। सर्वतीर्थात्मिके सर्वमन्त्रात्मिके सर्वयन्त्रात्मिके सर्वशक्त्यात्मिके सर्वपीडात्मिके सर्वतत्त्वात्मिके सर्वविद्यात्मिके सर्वयोगात्मिके सर्वनादात्मिके सर्वशब्दात्मिके सर्वविश्वात्मिके सर्ववर्गात्मिके सर्वसर्वात्मिके सर्वगे सर्वरूपे जगन्मातृके पाहि मां पाहि मां पाहि मां। देवि तुभ्यां नमो देवि तुभ्यां नमो देवि तुभ्यां नमो नमः। इति श्यामलादण्डकं सम्पूर्णम्।